विषयः व्याकरणं। प्रस्तोत पंडितराजः एन्.टी. श्रीनिवास अय्यंगार, बेंगलूरु। अष्टाध्याय्याः प्राकरणिकं स्वरूपम्। प्रथमे अध्याये प्रथमे पादे संज्ञाप्रकरणं परिभाषाप्रकरणं च उक्तमस्ति। अत्र आहत्य पञ्चसप्ततिसूत्राणि सन्ति। प्रथमाध्यायस्य द्वितीये पादे अतिदेशप्रकरणं, स्वरप्रकरणं तथा एकशेषप्रकरणम् उक्तमस्ति। अस्मिन् पादे त्रिसप्ततिसूत्राणि सन्ति। प्रथमाध्यायस्य तृतीये पादे प्रथमतः इत्संज्ञाप्रकरणं, तदनन्तरम् आत्मनेपदप्रकरणम्, अनन्तरं परस्मैपदप्रकरणम् इति प्रकरणत्रयं वर्तते। अस्मिन् पादे 93 सूत्राणि सन्ति। प्रथमाध्यायस्य चतुर्थे पादे आरम्भे संज्ञाप्रकरणं, तदनन्तरं कारकप्रकरणम् इति मिलित्वा 10,100 सूत्राणि सन्ति। एवं प्रथमाध्याये 1,50,300 सूत्राणि सन्ति। इदानीं द्वितीयाध्यायं प्रति गच्छामः। द्वितीयाध्यायस्य प्रथमे पादे सम्पूर्णं समासप्रकरणम् अस्ति। 270 सूत्राणि अस्मिन् पादे भवन्ति। द्वितीयाध्यायस्य द्वितीये पादे समासप्रकरणशेषः तथा पूर्वनिपातप्रकरणम् इति प्रकरणद्वयं 38 सूत्रेषु विवृतमस्ति। द्वितीयाध्यायस्य तृतीये पादे सम्पूर्णं विभक्तिप्रकरणम् उक्तमस्ति। अस्मिन् 73 सूत्राणि भवन्ति। द्वितीयाध्यायस्य चतुर्थे पादे एकवद्भावप्रकरणं प्रारम्भे, तदनन्तरम् आर्धधातुकनिमित्तकप्रकृत्यादेशप्रकरणम्, अनन्तरं लुप्तप्रकरणम् इति प्रकरणत्रयं विद्यते। 84 सूत्राणि अस्मिन् पादे भवन्ति। एवं द्वितीयाध्याये आहत्य 67,200 सूत्राणि भवन्ति। व्याकरणशास्त्रं शब्दानां साधुसाधु विवेचनं कृत्वा साधून् शब्दान् यथावत् दर्शयति। परममान्येन पाणिनिना 8 अध्यायैः व्याकरणशास्त्रं प्रकाशितं। प्रत्यध्यायं 4 पादाः विभज्य दर्शिताः। संज्ञाप्रकरणमारभ्य क्रमेण परिभाषाप्रकरणं, सन्धिप्रकरणं, तत्रापि अच्छन्दिः, हल्सन्धिः, विसर्गसन्धिः, स्वादिसन्धिः इति सन्धिप्रकरणं प्रतिपाद्य ततः शब्दाधिकारं, तत्र च अजन्तपुल्लिङ्गशब्दं, ततः अजन्तस्त्रीलिङ्गशब्दं शब्दान्, ततः अजन्तनपुंसकलिङ्गशब्दांश्च प्रदर्श्य ततः हलन्तपुल्लिङ्गशब्दान्, ततः हलन्तस्त्रीलिङ्गशब्दान्, ततश्च हलन्तनपुंसकलिङ्गशब्दांश्च स्वरूपतः दर्शयित्वा अनन्तरम् अव्ययशब्दान्, ततः स्त्रीप्रत्ययान्तशब्दान् प्रकटीकृत्य अनन्तरं कारकप्रकरणं, प्रथमादि विभक्त्यन्तशब्दांश्च प्रदर्श्य ततः अवीभावसमासप्रकरणम्, अनन्तरं तत्पुरुषबहुव्रीः द्वन्द्वसमासान्, अथ च एकशेषप्रकरणं, ततः सर्वसमासप्रकरणं, सर्वसमासशेषप्रकरणं, ततः सर्वसमासान्तप्रकरणं, ततश्च अलुक्समासप्रकरणम्, अनन्तरं समासाश्रयविधिप्रकरणं, ततः तद्भृतप्रत्ययान्तशब्दप्रकरणं, तद्वर्तिनः अन्तर्विभागांश्च प्रदर्श्य ततः द्विरुक्तप्रकरणम्, अनन्तरं भ्वाद्यदादिजुहोत्यादि, भ्वाद्यदादिजुहोत्यादि, दिवादिस्वादिरेव च तुदादिः रुदादिः चुरादीन् वर्णयामास। स्पष्टं प्रकटीचकार भट्टोजीदीक्षितः सिद्धान्तकौमुद्यां। ततश्च निच् प्रकरणं, ततः सन्नन्तान् शब्दान्, ततः यङ्लुगन्तशब्दान्, अनन्तरं तिङन्तनामधातुप्रकरणं क्रमेण कृदन्तशब्दस्वरूपं च वर्णयित्वा अन्ते वैदिकप्रकरणम्, अत्र च वैदिकानां शब्दानां स्वरूपं च स्पष्टं प्रदर्शयामास भट्टोजीदीक्षितः। भट्टोजीदीक्षितः सिद्धान्तकौमुदीग्रन्थे सर्वं सुस्पष्टं प्राचीकचत्। सिद्धान्तकौमुद्याः बालमनोरमा व्याख्या च मूलग्रन्थस्य अधस्तात् लिखिता सिद्धान्तकौमुदी ग्रन्थे सर्वेषां शब्दानां स्वरूपं यथावत् स्पष्टं प्रादर्शि।
अष्टाध्याय्याः प्राकरणिकं स्वरूपं प्रथमे अध्याये प्रथमे पादे संज्ञाप्रकरणं परिभाषाप्रकरणं च उक्तमस्ति। अत्र आहत्य 75 सूत्राणि सन्ति। प्रथमाध्यायस्य द्वितीये पादे अतिदेशप्रकरणं स्वरप्रकरणं तथा एकशेषप्रकरणम् उक्तमस्ति। अस्मिन् पादे 73 सूत्राणि सन्ति। प्रथमाध्यायस्य तृतीये पादे प्रथमतः इत्संज्ञाप्रकरणं तदनन्तरम् आत्मनेपदप्रकरणम् अनन्तरं परस्मैपदप्रकरणम् इति प्रकरणत्रयं वर्तते। अस्मिन् पादे 93 सूत्राणि सन्ति। प्रथमाध्यायस्य चतुर्थे पादे आरम्भे संज्ञाप्रकरणं तदनन्तरं कारकप्रकरणम् इति मिलित्वा 10,100 सूत्राणि सन्ति। एवं प्रथमाध्याये 1,50,300 सूत्राणि सन्ति। इदानीं द्वितीयाध्यायं प्रति गच्छामः। द्वितीयाध्यायस्य प्रथमे पादे सम्पूर्णं समासप्रकरणम् अस्ति। 270 सूत्राणि अस्मिन् पादे भवन्ति। द्वितीयाध्यायस्य द्वितीये पादे समासप्रकरणशेषः तथा पूर्वनिपातप्रकरणम् इति प्रकरणद्वयं 38 सूत्रेषु विवृतमस्ति। द्वितीयाध्यायस्य तृतीये पादे सम्पूर्णं विभक्तिप्रकरणम् उक्तमस्ति। अस्मिन् 73 सूत्राणि भवन्ति। द्वितीयाध्यायस्य चतुर्थे पादे एकवद्भावप्रकरणं प्रारम्भे तदनन्तरम् आर्धधातुकनिमित्तकप्रकृत्यादेशप्रकरणम् अनन्तरं लुप्तप्रकरणम् इति प्रकरणत्रयं विद्यते। 84 सूत्राणि अस्मिन् पादे भवन्ति। एवं द्वितीयाध्याये आहत्य 67,200 सूत्राणि भवन्ति। तृतीयाध्याये प्रथमे पादे प्रत्ययाधिकारः प्रथमं, धातुसंज्ञाप्रयोजकप्रत्ययप्रकरणं, श्ल्यादेशप्रकरणं, विकरणप्रत्ययप्रकरणं, कृत्यप्रकरणं तथा कृत्प्रत्ययप्रकरणं च 150 सूत्रेषु विवृतमस्ति। तृतीयाध्यायस्य सम्पूर्णस्य प्रत्ययाधिकारत्वम् अनुवर्तते। अस्य अध्यायस्य द्वितीये पादे कृत्प्रत्ययप्रकरणस्य अनुवर्तनं तदनन्तरं भूतार्थककृत्प्रत्ययप्रकरणम् अनन्तरं वर्तमानार्थककृत्प्रत्ययप्रकरणं ताच्छीलिककृत्प्रत्ययप्रकरणम् इत्येतानि 88,100 सूत्रेषु विवृतमस्ति। तृतीयाध्यायस्य तृतीये पादे भावार्थककृत्प्रत्ययप्रकरणं प्रथमतः तदनन्तरं खलर्थकप्रत्ययप्रकरणं लकारार्थप्रकरणं च 67,100 सूत्रेषु उक्तमस्ति। तृतीयाध्यायस्य चतुर्थे पादे वैदिकप्रत्ययप्रकरणं प्रथमतः त्वाणमुल् प्रकरणं तदनन्तरम् आख्यातप्रत्ययप्रकरणम् अनन्तरम् इति मिलित्वा 17,100 सूत्राणि भवन्ति। एवम् आहत्य तृतीयाध्याये 31,600 सूत्राणि विद्यन्ते। इदानीं चतुर्थाध्यायं पश्यामः। अस्य अध्यायस्य प्रथमे पादे स्त्रीप्रत्ययप्रकरणम् अनन्तरं तद्धिताधिकारः प्रारभ्यते। अपत्यादिसाधारणप्रत्ययप्रकरणं तत्र अनन्तरम् अपत्यप्रकरणम्। एवं चतुर्थाध्यायस्य प्रथमे पादे 8,70,100 सूत्राणि सन्ति। चतुर्थाध्यायस्य द्वितीये पादे तद्धितेषु रक्ताद्यर्थकप्रकरणं, चातुरर्थिकप्रकरणं, शैषिकप्रकरणं च 45,100 सूत्रेषु उक्तमस्ति। चतुर्थाध्यायस्य तृतीये पादे विकारार्थकप्रकरणं पूर्णं विद्यते। एतस्मिन् 8,60,100 सूत्राणि भवन्ति। चतुर्थाध्यायस्य चतुर्थे पादे ठगधिकारप्रकरणं प्रारम्भे अनन्तरं प्राग्हितीयप्रकरणं च 44,100 सूत्रेषु विवृतमस्ति। एवं चतुर्थाध्यायस्य
संहतसूत्रसङ्ख्या 35,600 भवति। इदानीं पञ्चमाध्यायस्य विवरणं पश्यामः। पञ्चमाध्यायस्य प्रथमे पादे च यद्विधिप्रकरणं प्रारम्भे, आर्हीयप्रकरणं तदनन्तरं भावकर्मार्थकप्रत्ययप्रकरणम् इत्येतानि सन्ति। अत्र 36,100 सूत्राणि सन्ति। पञ्चमाध्यायस्य द्वितीये पादे पाञ्चमिकप्रकरणं, मत्वर्थीयप्रकरणम् इत्येते स्तः। 40,100 सूत्रेषु एतानि विवृतानि। पञ्चमाध्यायस्य तृतीये पादे विभक्तिसंज्ञकप्रत्ययप्रकरणं प्रारम्भे, आतिशायनिकप्रत्ययप्रकरणं तदनन्तरम् इति 19,100 सूत्राणि भवन्ति। पञ्चमाध्यायस्य चतुर्थे पादे स्वार्थिकप्रत्ययप्रकरणं प्रथमतः, समासान्तप्रत्ययप्रकरणं तदनु इति 6,100 सूत्राणि भवन्ति। पञ्चमाध्यायस्य संहतसूत्रसङ्ख्या 55,500 सूत्राणि इत्येतत् किञ्चिदिव आश्चर्यजनकं। पञ्चमाध्याये सर्वं पञ्चसङ्ख्यया भवति। इदानीं षष्ठाध्यायं प्रति गच्छामः। षष्ठाध्यायस्य प्रथमे पादे आरम्भे धातुद्वित्वप्रकरणम्, अनन्तरं सम्प्रसारणप्रकरणम्, आत्वप्रकरणम्, अच्सन्धिप्रकरणं, सुडागमप्रकरणं तथा स्वरप्रकरणम् इत्येतानि भवन्ति। अत्र सूत्रसङ्ख्या 23,200 भवति। एष एव पादः अष्टाध्याय्याम् अत्यन्तग्राघिष्ठः भवति। षष्ठाध्यायस्य द्वितीये पादे सम्पूर्णं स्वरप्रकरणमेव अनुवर्तते। अस्मिन् 19,200 सूत्राणि सन्ति। षष्ठाध्यायस्य तृतीये पादे प्रारम्भे अलुप्रकरणं, तदनन्तरं पुंवद्भावप्रकरणं, तदनु औत्तरपदिक आदेशप्रकरणम् इति भवन्ति। अस्मिन् पादे 19,40,100 सूत्राणि सन्ति। षष्ठाध्यायस्य चतुर्थपादादारभ्य अङ्गाधिकारः प्रवर्तते। अत्र असिद्धकाण्डं तथा भाधिकारः इत्येते स्तः। अस्मिन् पादे 75,100 सूत्राणि सन्ति। एवं षष्ठाध्यायस्य संहतसूत्रसङ्ख्या 36,700 सूत्राणि। षष्ठाध्याये एव अति दीर्घोऽस्ति अष्टाध्याय्याम्। इदानीं सप्तमाध्यायं प्रति गच्छामः। सप्तमाध्यायस्य प्रथमे पादे आरम्भे झादेशप्रकरणं, युष्मदस्मत् प्रकृतिप्रत्ययादेशप्रकरणं तदनन्तरं नुट् प्रकरणं तथा नुम् प्रकरणम् इति 3,100 सूत्रेषु प्रथमे पादे विवृतानि सन्ति। सप्तमाध्यायस्य द्वितीये पादे सिचिवृद्धिप्रकरणम् आरम्भे, इडागमप्रकरणं तदनु युष्मदस्मत्प्रकृत्यादेशप्रकरणं वृद्धिप्रकरणञ्च वर्तन्ते। अत्र 18,100 सूत्राणि सन्ति। सप्तमाध्यायस्य तृतीये पादे आरम्भे वृद्धिप्रकरणम्, अनन्तरं निनिमित्तक आगमप्रकरणं, तदनु कुत्वप्रकरणम्, अन्ते गुणप्रकरणम् इति 20,100 सूत्राणि सन्ति। सप्तमाध्यायस्य चतुर्थे पादे आरम्भे ह्रस्वप्रकरणम्, अनन्तरम् अभ्यासविकारप्रकरणम् इति आहत्य 97 सूत्राणि सन्ति। एवं सप्तमाध्यायस्य संहतसूत्रसङ्ख्या 38,400 सूत्राणि। इदानीम् अन्तिमे अष्टमाध्यायं प्रति गच्छामः। अष्टमाध्यायस्य प्रथमे पादे पदद्वित्वप्रकरणं प्रारम्भे, अनन्तरं वैदिकस्वरप्रकरणम् इत्युभौ स्तः। अस्मिन् पादे 74 सूत्राणि सन्ति। अष्टमाध्यायस्य द्वितीयपादादारभ्य असिद्धकाण्डः प्रवर्तते। इतः परम् अवशिष्टपादत्रयस्य त्रिपादी
इत्यपि निर्देशः क्रियते। अस्मिन् अष्टमाध्यायस्य द्वितीये पादे पूर्वं सलोपप्रकरणम्, अनन्तरं लत्व कुत्व ढत्व घत्व धत्वादिप्रकरणम्, अनन्तरं निष्ठानत्वप्रकरणं प्लुतप्रकरणञ्च इति मिलित्वा अष्टोत्तरशतं सूत्राणि सन्ति। अष्टमाध्यायस्य तृतीये पादे ऋत्वप्रकरणम् आरम्भे विसर्गादेशप्रकरणं तदनु षत्वप्रकरणम् इति 19,100 सूत्राणि सन्ति। अष्टमाध्यायस्य चतुर्थे पादे शास्त्रस्य अन्तिमे पादे प्रथमं नत्वप्रकरणम्, अनन्तरं व्यञ्जनसन्धिप्रकरणं तथा अन्ते वैदिकस्वरप्रकरणम् इति 68 सूत्राणि भवन्ति। अष्टमाध्यायस्य संहतसूत्रसङ्ख्या 69,300 सूत्राणि। एवम् अष्टाध्याय्याः मिलित्वा 2,900,300 सूत्राणि भवन्ति इति विज्ञेयम्। परमपूज्यः श्रीरामानुजाचार्यः शारीरिकमीमांसासूत्राणां बोधायनमहर्षिप्रणीतवृत्तिग्रन्थसारिणीं नातिविस्तृतां नातिसंक्षिप्ताञ्च व्याख्यां प्रणिनाय। एवं हि श्रूयते कदाचित् दिगन्तवास्तव्यप्रतिमतकथक निज विजयाय प्रस्थितः रामानुजः वाराणस्यां सरस्वतीभण्डारम् अभ्ययात्। तत्र च भारती स्वयमेव अस्य अभिमुखम् आगत्य तस्य यथा कप्यासं पुण्डरीकाक्षम् इत्यस्याः श्रुतेः अर्थं ब्रूहि इत्यपृच्छति। यतिपतिः श्रीरामानुजः सम्यगर्थं व्यरूपयत्। तच्छ्रुत्वा तुष्टावतं रामानुजं शारदा तत्कृतं च भाष्यं स्वशिरसा सम्भाव्य तवैवेदं श्रीभाष्यकार इति नाम युज्यते इत्युक्त्वा सादरं तं विसृजति। एवं वयं संयमि सार्वभौमः गाथागतानां गलति गमनिका कापिली क्वापिली न क्षीणा काणादवाणी द्रुहिणहरगिरसौरभं नारभन्ते क्षामा कौमारिलोक्तिः जगति गुरुमतं गौरवाद्दूरवान्तं का शङ्करादेः भजति यतिपतौ भद्रवेदीं त्रिवेदीम् इति विशिष्टाद्वैतसिद्धान्तं सर्वतोमुखं तत्परिपन्थिनश्च वादाहवैः निरुन्धन् उवास। विशिष्टाद्वैतसिद्धान्तशब्दस्य कोऽर्थ इति चेत् उच्यते सिद्धान्तशब्दः प्रामाणिकतया परिगृहीतार्थवाचि। द्वयोर्भावः द्वितैवद्वैतं भेद इत्यर्थः नद्वैतम् अद्वैतम् अभेदः। विशिष्टस्य अद्वैतं विशिष्टाद्वैतं स्वव्यतिरिक्त समस्त चेतनाचेतनविशिष्टं ब्रह्म एकमेव तत्त्वमिति प्रतिपादयते। रामानुजीयं मतं विशिष्टाद्वैतसम्प्रदाय इति व्यपदिश्यते।